नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भ्वादिपाठे भवतां समेषां श्रोतॄणां स्वागतम् अस्ति। विगते पाठे शाख्री श्लाख्री व्याप्तौ इत्यन्तं धातूनां रूपाणि निगदितानि। ततः अग्रे उख उखि इत्यादीनां धातूनां रूपाणि अद्य वक्तुं प्रक्रम्यते अस्माभिः। प्रथमं धातवः वाच्याः। एकत्रैव बहवः धातवः सन्ति, सर्वेपि गत्यर्थाः सन्ति। प्रायः खकारान्ताः गकारान्ताश्च सन्ति। धातवः पठ्यन्ते उख उखि वख वखि मख मखि णख णखि रख रखि लख लखि इख इखि ईखि वल्ग रगि लगि अगि वगि मगि टगि त्वगि श्रगि श्लगि इगि ऋगि लिगि गत्यर्थाः। उख इत्यारभ्य ईखि पर्यन्तं ये धातवः, ईखि पर्यन्तं ये धातवः ते खकारान्ताः सन्ति। ततः अग्रे वल्ग धातुम् आरभ्य लिगि धातु पर्यन्तं ये धातवः ते गकारान्ताः सन्ति। उक्तम् एव किमुक्तं द्वितीयान्ताः पंचदश। पंचदश संख्यायाम् उख इत्यारभ्य ईखि धातु पर्यन्तं पंचदश धातवः सन्ति। ये द्वितीयान्ताः कवर्ग द्वितीय खकारान्ताः सन्ति। तृतीयान्तास्त्रयोदश। ततः अग्रे वल्ग इत्यारभ्य लिगि पर्यन्तं त्रयोदश धातवः सन्ति। कवर्ग तृतीय गकारान्ताः। इह खान्तेषु ऋख त्रख त्रिखि शिखि इत्यपि चतुरः केचित् पठन्ति। केचन आचार्याः चतुरः धातून् अधिकान् पठन्ति। ते सन्ति ऋख त्रख त्रिखि शिखि इति चत्वारोऽपि खकारान्ताः। अभ्यासस्य सवर्णे उख धातोः लिटि लकारे अभ्यासस्य उमङादेशं विधातुम् इदं सूत्रम् उपस्थाप्यते। अभ्यासस्य सवर्णे इति सूत्रेण किं भवति? अभ्यासस्य इवर्णस्य उवर्णस्य च स्थाने इवं इयं उवं एतौ आदेशौ भवतः। प्रथमं सूत्रस्य अर्थो वक्तव्यः। अभ्यासस्य सवर्णे इति सूत्रे पदद्वयम् अस्ति। अभ्यासस्य इति षष्ठे एकवचनान्तम्, असवर्णे इति सप्तम एकवचनान्तम्। न सवर्ण असवर्ण तस्मिन् असवर्णे। अचिष्णु धातु ध्रुवाम् एयोर्यङौ इति सूत्रात् श्नु धातु ध्रुवाम् इति पदं त्यक्त्वा अन्यानि त्रीणि पदानि अत्र अनुवर्त्यन्ते। अचि योः इयङौ इति। अचि इत्यस्य अन्वयः असवर्णे इति सप्तम्यन्तेन पदेन भवति। असवर्णे अचि परतः। किं भवति असवर्णे अचि परतः?
योः इति षष्ट्यन्तम् इश्च उश्च इति यु तयोः षष्ठी द्विवचने रूपं योः इदं विशेषणं वर्तते अभ्यासस्य तत्र तदन्त विधिर्भवति अतः योः इत्यस्य अर्थः भवति इवर्णान्तस्य उवर्णान्तस्य च अभ्यासस्य इकारान्तः यः अभ्यासः उकारान्तश्च यः अभ्यासः तस्य अभ्यासस्य किं भवति इयं उमङ्गौ भवतः क्रमेण इकारस्य इयं उकारस्य स्थाने उवङ् आदेशौ भवतः यथा अचिष्णुभ्रुवाङ् इति सूत्रेण इकारोकारयोः इयं उमङ्गौ भवतः तेन तु श्नु प्रत्ययान्तस्य अङ्गस्य इवर्णो वर्णान्तस्य धातोः भ्रू इत्यस्य च अङ्गस्य भवति अत्र तु तेन सूत्रेण इयं उमगादेशौ न प्राप्नुतः यतोहि अत्र अभ्यासस्य इवर्णस्य उवर्णस्य च विधेयौ एतौ आदेशौ अतः पृथक् सूत्रं कृतं तेन अजादि प्रत्यये परतः भवति अनेन प्रत्यये परतः न भवति किन्तु उत्तरखण्डे यः धातोः आदिरवयवः अच तस्मिन् परतः भवति सूत्रस्य अर्थः जातः कः अर्थः इवर्णान्तः उवर्णान्तश्च यः अभ्यासः तस्य अभ्यासस्य इयं उमङ्गौ आदेशौ स्तः असवर्णे अचि परे सति अयं सूत्रार्थः निष्पन्नः अभ्यासस्य इवर्णो वर्णयोः इयं उमङ्गौ स्तः असवर्णे अचि अलोन्त्यस्य इति सूत्रेण अन्त्यस्य आदेशः प्राप्तो भवति तं बाधित्वा इयं उमङ्गौ अनेकालौ स्तः अतः अनेकाल्त्वात् अनेकाल षित् सर्वस्य इत्यनेन सर्वादेशौ प्राप्तौ भवतः तमपि बाधित्वा ङित्वात् अन्त्यादेशो भवति यङ् अपि उवङ् अपि प्रत्येकम् आदेशः ङित्वात् अन्त्यस्य अभ्यासस्य यः अन्त्यः इवर्णान्तः यः अभ्यासः तस्य यः अन्तः इकारः तस्य इकारस्य इयङ् भवति एवमेव उवर्णान्तः यः अभ्यासः तस्य यः अन्तः उकारः तस्य उकारस्य स्थाने उवङ् आदेशो भवति अतएव वृत्तौ लिखितम् इवर्णो वर्णयोः निच्च इति सूत्रेण अन्त्यस्य भवति अतएव लिखितम् इवर्णो वर्णयोः अस्तु सूत्रार्थः सम्पन्नः इदानीं धातोः रूपाणि वक्तव्यानि प्रथमम् उख धातोः लटि लकारे रूपाणि वदन्तु उख धातुः लघुपदः अस्ति उक्तायाः शपि परे गुणो भवति उकारस्य गुणः ओकारो भवति अतः लटि रूपाणि भवन्ति ओखति ओखतः ओखन्ति ओखसि ओखतः ओखथ ओखामि ओखावः ओखामः इदानीं लिटि तदर्थमेव इदं सूत्रम् उपन्यस्तम् उखधातोः लिटि लकारे प्रथम पुरुषैकवचने तिवादेशे तिपः णलादेशे उख अ इत्यत्र उख इत्यस्य धातोः लघुपदत्वात् उगन्त लघुपद गुणः प्राप्तः तं बाधित्वा प्रथमं द्विर्वचने चि इति सूत्रेण द्वित्वनिमित्ते अचि परे अच आदेशो न स्यात् द्वित्वे कर्तव्ये इति सूत्रेण प्रथमं किं भवति लिटि धातोरणभ्यासस्य इति धातोः द्वित्वं भवति धातोः द्वित्वे कृते उख उख पूर्वस्य अभ्यास संज्ञायाम् हलादिशेषे उ उख
अ इति रूपं जायते। अत्र उख इत्यत्र उकारौ स्तः, अभ्यासे उकारः, उत्तरखण्डे च उकारः, तयोः उकारयोः स्थाने अकः सवर्णे दीर्घः इति सवर्ण दीर्घः प्राप्तः। किंच अणलि प्रत्यये परतः लघुपदस्य धातोः उख इत्यस्य उगन्त लघुपद गुणः अपि प्राप्तः। तत्र सवर्ण दीर्घं बाधित्वा पूर्वं गुणो भवति। यतोहि सवर्ण दीर्घः यद्यपि वारणकार्यतया अंतरंग कार्यं तथापि गुणः अंगस्य भवति। उगन्तस्य लघुपदस्य च अंगस्य इको गुणो भवति। सार्वधातुकार्धातुकयोः गुणः अंग कार्यम्, अतः सवर्ण दीर्घं बाधित्वा पूर्वं गुणो भवति। गुणे कृते उकारस्य ओकारे किं रूपं भवति? उ ओख अ, उ ओख अ। अस्यां स्थितौ इदं सूत्रं प्रवर्तते। किम्? अभ्यासस्य सवर्णे उ ओख अ इत्यत्र उकारस्य अभ्यासस्य यण प्राप्तः। अचि परे इको यणचि अच पर विद्यते ओकारः, तस्मिन् परतः उकारस्य इकः यण प्राप्तः। तं यणं बाधित्वा अनेन सूत्रेण उमङादेशो भवति। सूत्रं घटयतु। उवर्णान्तः यः अभ्यासः सः वर्तते उ इति। उ एव उवर्णान्तः अस्ति। व्यपदेशिवद् भावेन उकारः एव उकारान्तः वर्तते। देवदत्तस्य एक एव पुत्रः, स एव ज्येष्ठः, स एव कनिष्ठः, स एव मध्यमः। आद्यन्तवदेकस्मिन् इति परिभाषा वर्तते। तस्यापि विस्तृतं रूपं व्यपदेशिवदेकस्मिन् इति। व्यपदेशिवद् भावेन अभ्यासः उकारान्तः कः? उहु। तस्य असवर्णे अचि परे असवर्णः अच ओकारः। उकारस्य सवर्णः ओकारो नास्ति, अपितु असवर्णः अस्ति। सवर्ण संज्ञा तो तुल्यास्य तुल्य प्रयत्नयोः मध्ये भवति। उकारस्य ओकारस्य च स्थान भेदः अस्ति। उपपद्मानीयानाम् ओष्ठौ उकारः ओष्ठ्यः। उकारस्य ओदौतोः किम्? ओदौतोः कंठोष्ठम्, एदैतोः कंठतालु, ओदौतोः कंठोष्ठम्। कंठश्च ओष्ठौ च स्थानं वर्तते ओकारस्य, अतः स्थान भेदः अस्ति। उकारस्य कंठः स्थानं नास्ति, ओकारस्य कंठः अपि स्थानमस्ति, अतः स्थान भेदात् उकारस्य ओकारस्य च सवर्ण संज्ञा न भवति। अकारस्य यावन्तो भेदाः ते सवर्णाः, इकारस्य यावन्तो भेदाः अष्टादश ते सवर्णाः, एवमेव उकारस्य यावन्तो भेदाः ते परस्परं सवर्णाः भवन्ति। रडि इन्द्रि वर्णयोर्मिथः सावर्ण्यं वाच्यम् इति वार्तिकेन रडि इन्द्रि वर्णयोः स्थान भेदे अपि सवर्ण संज्ञा कृता वर्तते। एवं च असवर्णः अच् कः? ओकारः। तस्मिन् परे अभ्यासस्य उकारस्य उमङ् आदेशो भवति। उकारस्य स्थाने उमङ् आदेशे कृते तत्र उव इति अवशिष्यते। नकारस्य संज्ञा अकारः उच्चारणार्थः
तयोः निवृत्तिर्भवति उभङ्गादेशे कृते किं रूपं जातम् उब ओक् अ सम्मेलने उबोख इति रूपं सिद्धम्। ज्ञाता प्रक्रिया। द्विवचने बहुवचने च अतुसि उसी परतः उख अतुस उख उस अत्र तु प्रत्ययस्य असंयोगात् लिट् कित् इत्यनेन कित्वात् लघुपद गुणो न भवति। नलि गुणो भवति, अतुसि गुणो न भवति, उसी गुणो न भवति। गुणाभावे उख इत्यस्य द्वित्वे हलादिशेषे उ उख अतुस इत्यत्र किं भवति उकारयोः द्वयोः सवर्ण दीर्घो भवति। यतोहि अत्र तु गुणः न भवितुम् अर्हति किंति च इति निषेधात्। अतः सवर्ण दीर्घे कृते किं रूपं भवति ऊख अतुस सम्मेलने ऊखतुस ऋत्वे विसर्गे ऊखतुः बहुवचने ऊखुः। एवं च प्रथम पुरुषे रूपाणि जातानि उवोख ऊखतुः ऊखुः। मध्यम पुरुषे एवमेव उवोखिथ ऊखथुः ऊख। उत्तम पुरुषे उवोख ऊखिव ऊखिम। एवं लिटि रूपाणि जातानि। अत्र पंक्तयः सन्ति ताः अपि प्रथमं पठनीयाः व्याख्यातव्याश्च। पंक्तयः सन्ति अत्र उवोख इत्यग्रे पंक्तिरस्ति सन्निपात परिभाषया इजादेः इति आम् न। प्रश्नः कः अस्ति उवोख इत्यत्र द्वित्वादि कार्ये कृते उ उख अ इत्यत्र णलि धातोः लघुपद गुणे कृते किं रूपं जातम् उ ओख अ। इदानीम् उ ओख इत्यस्याम् अवस्थायां धातुः गुरुमान् संजातः। ओकारः गुरुः वर्तते। गुणात् प्राक् तु धातुः गुरुमान् नासीत्। अतः गुरुमत्वाभावात् इजादेश्च गुरुमतो नृच्छः इति आम् प्रत्ययस्य शंका नैव जाता। परंतु गुणानन्तरं धातुः गुरुमान् संजातः अस्ति इजादिस्तु वर्तत एव। अतः इजादेश्च गुरुमतो नृच्छः इति सूत्रेण उ ओख इति धातोः परः आम् प्रत्ययः तस्मान् न भवति इति अस्ति प्रश्नः शंका। व्याकरणे शंकाः भवन्ति सा शंका आगता। तस्याः शंकायाः समाधानं ग्रन्थकृता कृतम्। अत्र समाधानं लिख्यते। किं समाधानं सन्निपात परिभाषया इजादेः इति आम् न। अस्य उत्तरस्य कः अर्थः उ ओख अ इत्यत्र धातोः यः गुणः संजातः तत्र निमित्तं कः वर्तते लिट् वर्तते। लिटः आदेशः तिप् तिपः आदेशः णल्। णलि प्रत्यये आर्धातुके परतः लघुपदस्य उख इत्यस्य अंगस्य गुणो जातः। गुणे कृते एव धातुः गुरुमान् भवति। गुरुमत्व संपादकं किमस्ति निमित्तं लिट्। लिटः आदेशः तिप् तिपः आदेशः णल् णल् अस्ति। णलं निमित्तीकृत्य यः गुणः जातः तेन गुणेन यः धातुः गुरुमान् जातः तत् गुरुमत्वम् आदाय यदि आम् क्रियते तदा किं भविष्यति आम् प्रत्यय विधानानन्तरं किं भवति
आमः इति सूत्रेण आमः परस्य लुक् भवति। आमः परः कः? णल्, तस्य लुक् भविष्यति। तेन सन्निपात परिभाषा विरोधो भविष्यति। सन्निपात परिभाषा वर्तते सन्निपात लक्षणो विधि रनिमित्तं तद विघातस्य। सन्निपातः द्वयोः संयोगः, तं सन्निपातं निमित्तीकृत्य यो विधिः जायते स विधिः स्वस्यैव निमित्तभूतस्य सन्निपातस्य विघातं प्रति निमित्तं न भवति। अनौचित्यात्। अद्यत्वे तु तदेव उचितम्। यत् निमित्तीकृत्य जनाः वर्धन्ते तस्यैव मूलच्छेदनं प्रथमं कुर्वन्ति, अन्येषां पश्चात् स्वस्य निमित्तस्यैव हानिं कुर्वन्ति। परन्तु नेदं युक्तम् अयुक्तम् अस्ति। अत्र पश्यन्तु, यत् णल् निमित्तीकृत्य गुणादेशः जातः, येन गुणेन धातुः गुरुमान् जातः, तत् गुरुमत्वं स्वस्य निमित्तभूत णल् सन्निपातस्य विघातके आम् प्रत्यये। आम् प्रत्ययः नलः विघातको भविष्यति, अतः तस्मिन् आम् प्रत्यये निमित्तं भवितुं नार्हति। तस्मात् कारणात् गुणानन्तरम् अपि आम् प्रत्ययो न भवति इति पंक्तेः अस्याः अर्थः अवगतः। सन्निपात परिभाषया सन्निपात परिभाषा विरोधात् अत्र आम् न भवति। केचन व्याख्याकारास्तु व्याचक्षते यत् अत्र आमः प्राप्तिरेव नास्ति, यतो हि इजादेश्च गुरुमतो नृच्छः इति सूत्रे गुरुमान् यः शब्दः, तत्र गुरुशब्दात् यः मतु प्रत्ययः स मतु प्रत्ययः नित्ययोगे अर्थे वर्तते। यस्य धातोः गुरुणा सह नित्ययोगः अवयवावय विभाव संबंधः, तस्मादेव धातोः आम् प्रत्ययो भवति। स एव धातुः गुरुमान् भवति। अयः धातुः कदाचित् गुरुरहितः कदाचित् गुणाद्यनन्तरं गुरुमान् भवति, तस्मात् धातोः परः आम् प्रत्ययो न भवति। इत्येवं प्रकारेण आचार्याणां व्याख्याभेदाः भवन्ति। भवतु तर्हि समाधानम् इदं यत् अत्र आम् प्रत्ययो न भवति। सन्निपात परिभाषया इजादेः इति आम् न। उकतुः उकुः द्विवचने बहुवचने च प्रथम पुरुषे रूपाणि तु उक्तानि एव सर्वाणि। अत्रापि पंक्तिरस्ति। उकतुः उकुः द्विवचने बहुवचने यानि रूपाणि उक्तानि, तत्रापि ग्रंथकृता पंक्तिः लिखिता वर्तते। का पंक्तिरस्ति अत्र? इह। इह कुत्र? उकतुः इत्यत्र, उकुः इत्यत्र। एवमेव मध्यम पुरुषे अपि द्विवचने बहुवचने, उत्तम पुरुषे अपि द्विवचने बहुवचने सवर्ण दीर्घस्य अभ्यास ग्रहणेन ग्रहणात् ह्रस्वः प्राप्तो न भवति। सकृत् प्रवृत्तत्वात् आंगत्वाद्धि पर्जन्यवल्लक्षण प्रवृत्त्या ह्रस्वे कृते ततो दीर्घः वारणादांगम बलीयः इति न्यायात् परत्वाच्च। कः प्रश्नः अस्ति अत्र? उकतुः उकुः इत्यत्र अतुसि प्रत्यये उसी प्रत्यये च परे
धातोर्द्वित्वे हलादिशेषे उ उख अतुस् इत्यत्र उकारयोः स्थाने सवर्ण दीर्घैकादेशे किं रूपं जातम् ऊख अतुस् एवं बहुवचने ऊख उस् अत्र सवर्ण दीर्घ यः एकादेशः उ वर्तते तस्य पूर्वान्तपद भावे क्रियमाणे अन्तादिवच्च योऽयम् एकादेशः स पूर्वस्य अन्तवत् परस्य आदिवत् एकादेशः कः सवर्ण दीर्घः सः पूर्वस्य पूर्वः कः उकारः पूर्वः स्थानी वर्तते उकारः अभ्यास रूपः तद घटितः कः स उकार एव तस्य अन्तः कः स उकार एव उकारे किं वर्तते अभ्यासत्वं तत् अभ्यासत्वं यद् उकारे वर्तते दीर्घात् प्राक् तत् अभ्यासत्वं दीर्घैकादेशे उकारे आनीयते पूर्वान्तवद् भावे एकादेशः पूर्वान्तवद् भवति एकादेशः वर्तते उकारः दीर्घः तत्र दीर्घे उकारे पूर्वान्तवत्वेन पूर्वः यः स्थानी उकारः तद् घटितः समुदायः स एव उकारः तदन्तावयवः स एव उकारः तस्मिन् उकारे यत् अभ्यासत्वं तत् पूर्वान्तवत्वेन दीर्घे उकारे स्वीकृत्य तस्य ह्रस्वः कथं न भवति ह्रस्वः इति सूत्रेण अभ्यासस्य ह्रस्वो भवति अभ्यासः कः उकारः पूर्वान्तवद् भावेन तस्य ह्रस्वः स्यात् इति प्रश्नः ह्रस्वे कृते किं रूपं स्यात् उखतुः उखु कथं लिखितम् उखतुः उखुः इति अयमस्ति प्रश्नः तस्य प्रश्नस्य समाधानं कृतम् अस्ति अत्र इह सवर्ण दीर्घस्य अभ्यास ग्रहणेन ग्रहणात् सवर्ण दीर्घ या उकारः तस्य पूर्वान्तवद् भावेन अभ्यास शब्देन ग्रहणात् ह्रस्वः प्राप्तः इति पर्यन्तं शंका वर्तते प्रश्नः वर्तते ह्रस्वः प्राप्तः ह्रस्वः इति सूत्रेण तर्हि भवति कथं न उच्यते समाधीयते न भवति ह्रस्वादेशो न भवति कस्मात् कारणात् न भवति सकृत् प्रवृत्तत्वात् पूर्वमेव जातः अस्ति ह्रस्व उख अतुष इत्यस्याम् अवस्थायाम् अभ्यासः यः उकारः ह्रस्वः तस्य ह्रस्वस्यापि उकारस्य ह्रस्वः इति सूत्रेण उकारादेशो भवति यतो हि पर्जन्यवल् लक्षण प्रवृत्ति यथा मेघः न पश्यति कुत्र जलस्य आवश्यकता अस्ति तत्र वृष्टिः कार्या यत्र जलस्य आवश्यकता नास्ति तत्र वृष्टिः न कार्या सर्वत्रापि वर्षति नदीषु अपि समुद्रेषु अपि मरुषु अपि क्षेत्रेषु अपि रथ्यासु अपि सर्वत्र वर्षति तथैव शास्त्रम् अपि यत्र घटते तत्र प्रवर्तते एव शास्त्र प्रवृत्त्या रूप भेदः आगच्छतु न वा आगच्छतु ह्रस्वस्य स्थानेपि ह्रस्वो भवत्येव यतो हि सूत्रं घटते अभ्यासस्य ह्रस्वो भवति अभ्यासः अस्ति उकारः तस्य ह्रस्वः करणीयः सूत्र प्रवृत्तिः कर्तव्या ह्रस्वः इति सूत्रेण ह्रस्वस्यैव उकारस्य दीर्घात् प्राक् ह्रस्वादेशः संजातः अस्ति अतः दीर्घानन्तरं पुनः तस्य पूर्वान्तवद् भावेन अभ्यासत्वं स्वीकृत्य ह्रस्वादेशापादनं कर्तुं न शक्यते नोचितं यतो हि लक्ष्ये लक्षणं सकृदेव प्रवर्तते न तु वारं वारम् एकवारं ह्रस्व इति सूत्रं तत्र लक्ष्ये प्रवृत्तम् अस्ति अतः पुनः दीर्घानन्तरं कथं तस्य प्रवृत्तिः भवितुम् अर्हति
अवगतः न भवति कस्मान् न भवति सकृत् प्रवृत्तत्वात् एक वारं पूर्वं पूर्वं कदा दीर्घात् प्रागेव प्रवृत्तम् अस्ति ह्रस्वः इति सूत्रम् आंगत्वाद्धि परजन्यवल्लक्षण प्रवृत्त्या ह्रस्वे कृते ततो दीर्घः तदेव यदुक्तं तदेव उच्यते आंगत्वात् वारणादांगम बलीयः इति परिभाषया यद्यपि सवर्ण दीर्घम अंतरंगम तथापि अंतरंगम अपि दीर्घम बाधित्वा वारणादांगम बलीयः वारण कार्य अपेक्षया अंग कार्यम बलवत्तरम भवति अतः सवर्ण दीर्घम बाधित्वा उख अतुस् इत्यस्याम् अवस्थायां किं भवति अंगत्वात् अंगस्य बलीयस्त्वात् ह्रस्वस्यैव उकारस्य ह्रस्वादेशो भवति पर्जन्यवल्लक्षण प्रवृत्त्या भवतु नाम स्वरूपे कश्चन भेदो न भवति ह्रस्वादेशानन्तरं तदेव स्वरूपं तिष्ठति भवतु नाम तथापि लक्षणस्य शास्त्रस्य पर्जन्यवत् प्रवृत्तिर्भवति उपयोगम अनुपयोगम च दृष्ट्वा प्रवृत्तिर्न भवति ह्रस्वे कृते पूर्वं ह्रस्व संजातः तदनन्तरं दीर्घः अतः एकदा शास्त्रस्य प्रवृत्तिः संजाता अस्ति तदा पुनः तस्यैव शास्त्रस्य तस्मिन्नेव लक्षणे प्रवृत्ति शंका नोचिता वारणादांगम बलीयः इति न्यायात् वारणादांगम बलीयः इति परिभाषया वारणं सवर्ण दीर्घम अंतरंगम अपि बाधित्वा आंगत्वात् बहिरंगम अपि गुण किम अंगम कार्यम किम ह्रस्व बहिरंगम अपि ह्रस्व इति सूत्रेण अंगम कार्यम ह्रस्वादेशो भवति अतः पुनः दीर्घानन्तरं ह्रस्वादेशस्य काचन शंकैव नास्ति परत्वाच्च परत्वात् इति कथन विषये आचार्याः विवदन्ते परत्वात् इत्यस्य आवश्यकता नास्ति यदा वारणादांगम बलीयः इति परिभाषया अंतरंगम अपि बाधित्वा ह्रस्वस्य ह्रस्वादेशस्य प्रवृत्तिः उक्ता तदा परत्वात् इति कथनस्य संगतिः न दृश्यते इति व्याख्यात्रीणाम् आशयाः सन्ति अत्रैव पाठविरामो विधेयः लिटि लकारे रूपाणि सर्वाणि उक्तानि मन्ये अत्रैव अन्येषामपि लकाराणाम् एकैकं रूपं वक्तव्यं लिटि लकारे रूपाणि उक्तानि लुटि ओखिता लृटि ओखिष्यति लोटि ओखतु लङि औखत विधिलिङि ओखेत आशीर्लिङि उख्यात लुङि औखित लृङि औखिष्यात् एवं उखि धातोः रूपाणि जातानि।